स्वतः अत्यतिष्ठदिशाङ्गनं पुरुष एवेदं धर्मं यद्भूतमेतवमुतामदस्वशेषानः यदन्नेनाजिरोहदे यतवानसमहिमा अधोजाय पुरस्तादं नन्दश्री ॐ आञ्जनेयं दक्षामरमस्तु निदाप्रवचातु रामरमणमां जं रज्ञां कृपात्मं परस्तादुनोनायं ॐ शान्ति ओम ऋजाय नमः ओम ऋजाय भौमाय मंगलम स्वमृषानहम् अश्वपूर्वामलत्मध्यामश्चरादं प्रबोधिनीं प्रियं देवीम् उपप्रिये श्रीमहादेवी दिशां कांसोऽस्मितां हिरण्यप्राकात्मात्सान्तरं देवीं श्रुतं तत्त्वं देवीं वै नारायणं वैगमैदां प्रजाश्रुत्य यति नारायणात् प्रणोजायते मनसर्वेन्द्रियादिजा कम्मादिगोत्रपकृतिश्रुतिर्धर् नारायणात् ब्रह्मोजायते नारायणात् इंद्रोजायते नारायण प्रजापजायते नारायण भाग्यारित्याहं रुद्रजम्दां नारायण जस्वजं देव नारायण वृद्यं देवः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अंतर्भैः